तत्र श्रीर्विजयोर्भूतं ध्रुवाणि धर्मधर्ममा स्मृते सकल कल्याणि भाजना मित्रजाय जयपरशस्तवजं नित्यं प्रजानां शरणं परिप्लावस्तेषां जयस्तेषां तदस्तेषां पराभवायेषाम् इन्दीवरश्यामो हृदयस्थो जनार्दन आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं समकश्चैकदन्तश्च कपिलो गजकर्णिकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतर्घनाध्यक्षः पालचन्द्रोऽवधारिणः वक्रतुण्डशोर्भकर्णो हेरम्बस्कन्दपूर्वता षोडशैतानि नामानि यः प्रश्नश्रुण्याद्भिः विद्यारम्भे विवाहेता प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं च शिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये तभेस्फीर्तार्थसिद्ध्यर्थं पूजितो यस्सुरासुरैः सर्वविघ्नहरे तस्मै घनाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। सचीवरन्दराभ्यां नमः। स्वाहा वैश्वनर